सर्वेश्वराय महादेवाय त्रयंबकाय त्रिकांतकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम सहस्रशीर्षं देवं विश्वासं विश्वजम्बुवन् विश्वं नारायणं देवमक्षरं परमं पदं विश्वं परमानित्यं विश्वं नारायणं हरे विश्वमेवेदं पुरुषः सद्विश्वमवदेवते पतिं विश्वस्यात्मे शरणं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परोक्षोतिरात्मा नारायण परः नारायण परब्रह्मतत्त्वं नारायण परः नारायण परोध्याता ध्यानं नारायण परः यस्य किञ्चित् जगत् सर्वं दृश्यते श्रूयते विवाह अन्तर्बहिष्यतः सर्वं व्याप्य नारायण स्थितः अनन्तमव्यगं कविगं समुद्रे तं विश्वशम्भुवं पद्मकोशं प्रदेकाशं हृदयं प्राप्य लोकम् अधोनिष्ठाविदस्तान्दीनाभ्यामपरितिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगं शिलाविस्तुलं पत्याकोशसन्निभं तस्यान्ते शिशिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वातिर्विश्वतोमुखः सोग्रभर्गिवजन्तिष्ठन्नाहारमजनकविः तिर्यगूढवदशायीरश्मयस्य सन्तताः सन्तापयति स्वं देहमापादतनमस्तकः तस्य मध्ये मन्निशिका अनियोद्भाव्यवस्थितः नीलतो यदमध्यस्था विद्वल्लेखे ममस्वराः नीवारशूगवत्मन्वीपीताभासस्तिनोपमाः सत्याशिकाया मध्ये परमात्मा व्यवस्थितः सब्रह्म सशिव सरिन्द्रसोश्यरं परमस्वराट् हृदं सत्यपरब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि ॐ महादेवे च विद्महे विष्णुपत्नी च धीमहि ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि ॐ पुरुषाय विद्महे महासेनाय धीमहि ॐ भूतनादाय विद्महे भवपुत्राय धीमहि मंत्रपुष्पं समर्पयामि आत्मदर्शन नमस्कार करोमि। ओम यानि कानि च पापानि यन्मानवतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्रायिमां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो जनाधिप रक्ष रक्ष सुब्रह्मण्येश्वर रक्ष रक्षो हरिहरन्विज अनन्तकोटि आत्मदर्शन नमस्कारं समर्पयामि। बिल्कुल पूलेस्को नमस्कार చేస్తాను అంతా అయిపోయిన తర్వాత మీరు అందరూ లేచి ఓకే। ఓం లోకవీరం మహాపూజ్యం సర్వరక్షాకరం విభుం పార్వతీ హృదయానందం శాస్త్రారం ప్రణమామ్యహం విశ్వవంద్యం విష్ణు శంభో ప్రియం సుతం శుక్రప్రసాదనేతం శాస్త్రారం ప్రణమామ్యహం कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहं अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहं केरले केलिविग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहं नागमेतद्धो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तावसति मानसे प्रेमदपुराधीशं गणाधिपसमन्वितं गजारूढभं वन्दे शास्तारं कुलदैवतं माता पिता देवो महेश्वरः त्वं शास्तारं वन्दे महावैद्यं दयानिधिं